मङ्गलाचरणम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। एतावता अस्माभिः कानि कानि सूत्राणि पठितानि तेषां विषये संक्षेपेण अहं वदामि। ततः अग्रे यः विषयः अस्माकं प्रकृतं प्रकरणं वर्तते तस्मिन् विषये चर्चां कुर्मः। हलसन्धि मध्ये एतानि सर्वाणि सूत्राणि मुख्यानि भवन्ति। तेषु सूत्रेषु अपि मुख्यत्वेन तत्र कानिचन एव सूत्राणि लघुसिद्धान्तकौमुदौ स्थापितानि वर्तन्ते। तत्र क्रमेण यदि पश्यामः यत् वयं किं किं पठिष्यामः हलसन्धिप्रकरणे तद्विषये अत्र संक्षेपेण मया लिखितं वर्तते। जष्ट्वं प्रथमः प्रकारः, ततः चर्त्वं। जष्ट्वं सर्वदा तत्र प्राथम्येन कर्तव्यं भवति। तस्य एकं सूत्रं मया उक्तमासीत् झलां जशोन्ते, यत् लघुसिद्धान्तकौमुदौ तु वर्तते किन्तु तस्य क्रमः भिन्नः वर्तते तत्र। ततः चर्त्वं, श्चुत्वं, ष्टुत्वं, ततः अनुनासिकः, परसवर्णः, लोपः सन्धि, छत्वसन्धि, तथा अनुस्वारपरसवर्णः इत्यादिकं सर्वं तत्र क्रियते। तत्र मकारसम्बन्धिनः अपि नियमाः बहवः सन्ति। एतेषु सूत्रेषु अस्माभिः जष्ट्वम् अधीतं, चर्त्वम् अधीतं, श्चुत्वं, ष्टुत्वम्, अनुनासिकः, परसवर्णः, पूर्वसवर्णः, लोपः, पूर्वसवर्णः द्वितीयः प्रकारः अपि अधीतः। तत्र हकारस्य लोप इत्यादिकं कृत्वा अधुना छत्वविषये, पूर्वसवर्ण तथा छत्वविषये वयं पठन्तः स्म। अरे अस्तु, अधुना सन्धिप्रकारः वर्तते छत्वसन्धि। छकारादेशः भवति। सूत्रमस्ति शश्छोटी इति सूत्रं। शश्छोटी तत्र सूत्रार्थः एवं क्रियते। झयः परस्य शस्य छः वा अटि। तत्र लघुसिद्धान्तकौमुदौ यदि पश्यन्ति तत्र सन्धिं कृत्वा वाक्यरचना कृता वर्तते। झयः परस्य शस्य छो वा अटि इति न लिखितं, वाटि इति लिखितं। सन्धिप्रकारः भवन्तः जानन्ति, किन्तु अत्र स्पष्टतायै मया पृथक् पृथक् लिखितं, वा अटि इति। शश्छोटी इत्यस्मिन् सूत्रे तु झयः, परस्य इत्यादि पदानि अथवा वा इति पदं तु नास्ति चेत् तानि पदानि कुतः आनीतानि इति प्रश्नः सम्भवति, मनसि भवति एव। तत् कृत्वा अष्टाध्यायी सूत्रक्रमः फॉलो कर्तव्यः। तत्र यदि पश्यन्ति अष्टाध्यायीक्रमे पूर्वत्र सिद्धम् इत्यस्मिन् अधिकारे तत्र संहितायाम् इत्यस्य अपरः अधिकारः वर्तते। तत्र एव चतुर्थाध्याये पूर्वं सूत्रम् अस्माभिः पठितं, तदासीत् झयोः न्यतरस्यां
अन्यतरस्याम् इत्यस्य अर्थः कः? विकल्पेन अथवा वा। अस्तु, झयः इत्यस्य अर्थः झय प्रत्याहारः कश्चन वर्तते। झये झबघडधश् खपचटत चटतौ कपये शससर् हल् इत्यस्मिन् कपये इति पर्यन्त झ झ इति आरभ्य य कपय इति पर्यन्तं ये ये वर्णाः भवन्ति ते सर्वेपि झय प्रत्याहारे सम्मिलिताः चेत् झयः परस्य झय प्रत्याहारस्य अग्रे विद्यमानः यः शकारः तस्य शकारस्य स्थाने छकारादेशः भवति। कदा? निमित्तं किम्? अटि। मया पूर्वमेव उक्तं सूत्रेषु किं किं द्रष्टव्यं? तत्र सर्वप्राथम्येन प्रथमा विभक्ति द्रष्टव्या। यदा कदापि प्रथमा विभक्ति सूत्रे अथवा सूत्रार्थे आगच्छति तस्य कः अर्थः भवति? either it is going to be adesha or agama or other things, but mostly it would be adesha. So here if you see chha, let me use a laser. छः इस प्रथमान्त एकवचनम, यथा रामः तथा छः इति प्रथमान्त। नाम किं? छः इज गोइंग टू बी द आदेश इन दिस संधि, छकारादेश। ओके, किंतु कदा भवति? कुत्र भवति? किं निमित्ते, किं निमित्तं स्यात् तद् करणाय, छकारादेशः करणाय। तत्कृत्वा यद्यद् निमित्तं भवति तत् सर्वदैव सप्तमी विभक्तौ भवति। अट् इति प्रत्याहारः, तं प्रत्याहारं यदि चालयामः तस्य सप्तमी विभक्ति एकवचनं भवति अटि। यथा भूभृत् शब्दः अथवा जगत् शब्दः, तद् मेमरैस् कुर्वन्तु। अटि, हलि इत्यादिकं सर्वत्र उपयुज्यते। अचि सप्तम्यन्तं रूपम्। अस्तु, यदा यदा झयः परस्य शस्य, नाम तत् स्लैड् इतोपि स्पष्टीकरणाय दर्शयामि। हाँ, अत्र स्पष्टं भविष्यति। अत्र तद् प्लस् शिवः इति उदाहरणं वर्तते। तद् इति प्रथमं पदं, शिवः इति अपरं पदं। प्रथमस्य पदस्य अन्ते दकारः वर्तते। सः दकारः झय प्रत्याहारे भवति वा इति अन्वेष्टव्यम्। अस्ति वा झय प्रत्याहारे? किं किं भवति तत् एकवारं वदन्तु। माहेश्वरसूत्राणि जानन्ति खलु? अन्ये अपि, तृप्तिवर्या तथा कश्चन अपरः वर्तते, कैलासवर्यः। माहेश्वराणि जानन्ति खलु? माहेश्वराणि सूत्राणि सम्यक् न जानामि, किञ्चित् किञ्चित्। अस्तु, तेषां विषये पश्यामः अनन्तरं। हाँ, ये जानन्ति ते वदन्तु। झञ् प्रत्याहारे के वर्णाः भवन्ति? झ भा घा ढा ध, ज ब ग ड द, ख फ छ ठ थ, च ट त क प। झ, हाँ, सो क प। सो वर्गस्य चतुर्थाक्षरं, वर्गस्य तृतीयाक्षरं, वर्गस्य द्वितीयाक्षरं तथा प्रथमाक्षरम्। अस्तु, अत्र दकारः वर्गस्य तृतीयाक्षरं भवति इति कृत्वा झय प्रत्याहारे तदपि आगच्छति। अत्र झय प्रत्याहारे अस्ति, ततः किं भवेत्? शकारः भवेत्। झय प्रत्याहारात् शकारः स्यात्। अस्तु, शकारः अपि प्राप्तः,
किन्तु सः शकारः कीदृशः स्यात्? अटि। तस्य शकारस्य अनन्तरं तत्र अट् प्रत्याहारस्थ कश्चन वर्णः भवेत्। अट् प्रत्याहारे किं किम् आगच्छति? Like all vowels, all vowels and antastha varna, vyanjana. हाँ, all vowels अयुन् ऋलृक् एओङ् ऐ औच् हैवरट् इति पर्यन्तं। हयवरट् इति पर्यन्तं। हकारः तथा य व र, लकारः नास्ति, इन्क्लूड् नास्ति, सम्पूर्णानि तस्थवर्णानि न सन्ति, त्रय एव। अस्तु चेत् अस्य शकारस्य कः आदेशः भवति? छकारः। स्थितिः तादृक् भवेत्। कीदृक्? यत्र झय प्रत्याहारस्थ कश्चन वर्णः भवेत् तस्मात् शकारः भवेत्। शकारः अपि कीदृशः स्यात्? यस्य अनन्तरम् अट् प्रत्याहारस्थ कश्चन वर्णः भवेत्। अत्र अट् प्रत्याहारस्थ वर्णः कः? इ। इकारः अट् प्रत्याहारे आगच्छति इति कृत्वा तस्य शकारस्य किं भवति? छकारः भवति। तेन किं रूपं? तच् शिवः। अत्र दकारस्य चकारः कथं भवति भवन्तः पठितवन्तः। श्चुत्वसन्धिस्थोश्चुनाश्चुः तत् जानन्ति भवन्तः। चर्त्वः प्रथमतया दकारः कथम् आगतः? तत् इति प्रातिपदिकं। जलो जसान्त, जलां जषन्त इत्यनेन दकारः, दकारानन्तरं पुनः चर्त्वं बाय खरि च, तद् अनन्तरं स्तोश्चुनाश्चुः इत्यनेन श्चुत्वं कृतं, तच् इति अभूत्। तद् अनन्तरम् इदं सूत्रं प्रवर्तते। पश्यामः अधुना पुनः। सूत्रार्थः अवगतः वा? सूत्रार्थः एवम् अस्ति। झयः परस्य यः शकारः, झयः इति पञ्चमी विभक्ति स्वीकर्तुं शक्यते। झयात् अथवा झय प्रत्याहारात् परे किं स्यात्? शकारः स्यात्। शकारात् परे अपि किं स्यात्? अट् प्रत्याहारस्थ कश्चन वर्णः स्यात्। यदि तादृक् स्थितिः वर्तते चेत् शकारस्य स्थाने छत्वं भवति। छत्वं भवति नाम किं? छकारादेशः भवति। अधुना पश्यन्तु, सूत्रे पञ्चम्यन्तपदं वर्तते झयः, षष्ठ्यन्तपदं वर्तते शस्य। तस्य शस्य किं भवति? छत्वं भवति। प्रथमान्तपदं छो, छः इति प्रथमान्तं। छत्वादेश अथवा छकारादेशः भवति, किन्तु कदा? उच्यते अटि। अटि। अटि नाम किम्? अट् प्रत्याहारे परे सति इति वक्तव्यम्। अधुना स्पष्टं स्यात्। अहं पुनः प्रीवियस् स्लैड् प्रति गच्छामि। एतद् लघुसिद्धान्तकौमुदी अस्ति चेत् उद्घाटयन्तु। तत्र एवं लिखितं वर्तते, तत् प्लस् शिवः इति स्थितिः वर्तते। तत्र तत् शिव इत्यत्र दस्य श्चुत्वेन जकारे कृते, तत्र सर्वप्राथम्येन दकारस्य किं कृतम्? उच्यते दकारस्य श्चुत्वं कृतं। श्चुत्वं नाम किं? भवन्तः जानन्ति, स्तोश्चुनाश्चुः। सकार तथा तवर्गयोः शकार तथा च वर्गाभ्यां योगे किं भवति? श्चुत्वं भवति। अधुना अत्र दकारः वर्तते। दकारः कस्मिन् वर्गे आगच्छति? तवर्गे आगच्छति। तस्य शकारेण सह कः किं वर्तते? संयोगः वर्तते। यदा यदा वर्गस्थ कश्चन वर्णः शकार तथा तवर्गेण शवर्गेण शकारेण सह संयुज्यते तदा तदा तत्र किं भवति? सकार तवर्गयोः स्थाने शकार च वर्गः भवति। अधुना किं कृतं? जकारस्य किं दकारस्य किं भविष्यति? जकारः भवति। केन सूत्रेण? स्तोश्चुनाश्चुः। अस्तु, जकारे कृते सति
आफ्टर् डूयिङ्ग् जकारादेशः देन् खरीच इति सूत्रं। खरीच सूत्रं किं करोति? चर्त्वं करोति। खरीच नाम कठोरवर्णाः यदि परे भवन्ति चेत् जकारस्य पुनः चकारादेशः। अयं क्रमः तैः स्थापितः। सर्वप्राथम्येन तत्र तत् इति प्रातिपदिकं तस्य दकारः भवति बाय झलां जषोन्ते। अधुना तद् इति स्थितिः वर्तते। तद् इत्यत्र दकारस्य शकारस्य संयोगः अस्ति इति कृत्वा तत्र स्तोः श्चुनाश्चुः इति सूत्रम् आगच्छति। ततः पुनः यदा तस्य दकारस्य स्थाने जकारः भवति, जकारात् परे यदि खर् प्रत्याहारस्थ कश्चन वर्णः अस्ति चेत् पुनः दकारस्य चकारः। अस्तु, प्रथमः क्रमः जलां जषोन्ते। जलां जषोन्ते इत्यनेन दकारः अभूत्। ततः अनन्तरं स्तोहोश्चुनाश्चुः इत्यनेन दकारस्य स्थाने जकारे कृते, सः एव सूत्रार्थः। अस्तु, पुनः तज् इति अभूत्। तज् इत्यनन्तरं तस्य जकारस्य पुनः चकारः भवति बाय खरीच। तदेव अस्मिन् पङ्क्तौ, अस्यां पङ्क्तौ वरदराजाचार्यैः उक्तं। किं? तच्छिव इत्यत्र दस्य श्चुत्वेन नाम किं? स्तोहोश्चुनाश्चुः इति सूत्रेण जकारे कृते, जकारः कृतः। जकारे कृते सति अपि अग्रे किं भवति? खरीच, खरीच इति सूत्रेण जकारस्य चकारः, अत्र यः जकारः तस्य चकारः भवति। एतावत् एवं स्थितिः अभूत्। अनन्तरम् अस्य सूत्रस्य प्रवृत्तिः अधुना तत्र चकारः वर्तते। चकारः झय प्रत्याहारे आगच्छति। ततः शकारः आसीत्, शकारात् परे अट् वर्गः अस्ति इति कृत्वा तस्य शकारस्य छकारः भवति। तेन किं? रूपद्वयं। रूपद्वयं कस्मात्? वा इति उक्तत्वात् विकल्पेन छकारादेशः भवति। यदा छकारादेशः भवति तथा छत्वं कृत्वा तच्छिवः इति रूपं भवति। यदा छकारादेशः न भवति तदा तु पूर्वमेव तत्र सन्धिप्रकारः, क्षम्यताम्, अत्र शिवः इति एव लेखनीयं, मम दोषः। अस्तु, अयं सूत्रक्रमः सर्वदा फॉलो कर्तव्यः। कस्मात्? त्रिपादी इमानि सूत्राणि सर्वाणि अपि त्रिपादी सूत्राणि सन्ति इति कृत्वा त्रिपाद्यां सूत्रसङ्ख्याक्रमेण एव सूत्राणां प्रवृत्तिर्भवति इति कृत्वा पुनः पुनः तेषां सूत्राणां पारायणं कुर्वन्तु। अत्र यदि सन्देहः संशयः अस्ति अस्मिन् सूत्रे चेत् प्रष्टव्यः, नो चेत् अग्रे सरामः। पुनः एकदा संक्षेपेण वदामि। झय तत्र कंडीशन त्रयम्। सो देयर शुड बी झय प्रत्याहार, झय प्रत्याहारस्थ कश्चन वर्ण। देयर शुड बी either letter of jhay pratyahara. It should be followed by shakara, and that shakara should be followed by at pratyahara. That time what would happen? That shakara would change into chakara optionally, right? So let's see. Yeah, we have seen this one. Another example, सद प्लस शास्त्रम। अत्र सद शास्त्रम कः क्रमः अत्र भविष्यति? भवन्तः वदन्तु अधुना किं किं भविष्यति? सत् प्लस शास्त्रम। जलजसान्ते सच, सच प्लस शास्त्रम न, तत्तु भविष्यति, तत्तु अन्तिमं रूपं खलु। सज सर्वप्रथमं तत्र सत् शास्त्रम इति अस्ति। तस्य प्राथम्येन तत्र कार्यं किं करणीयं? प्रथमतः तत्र किं भविष्यति? सत् कारः वर्तते। झलां जलान् जषन्ते, तेन सूत्रेण किं भवति?
जष्ट्वं भवति। हम्म, तेन किं दकारः आगतः, तकारस्य स्थाने दकारः सद् इति अभूत्। अस्तु, ततः then स्तुत्वं श्चुत्वं भवति। हा, तेन रूपं किं, सज् शास्त्रम्। ओके, ततः then खरीच चर्त्वं खरीच, खरीच इत्यनेन चर्त्वं। पुनः यः जकारः कृतः तस्य किं, चकार चकारः भवति। अधुना पश्यन्तु, सच् प्लस् शास्त्रम् इति स्थितिः वर्तते, तद् अनन्तरम् अस्य सूत्रस्य प्रवृत्तिं कर्तुं शक्नुमः। सच् चकारः वर्तते, जय प्रत्याहारे आगच्छति। ततः शकारः वर्तते, शकारात् अनन्तरम् अट् प्रत्याहारस्थवर्णः अस्ति वा? शकारात् परम् आ इति वर्तते, आ इति अट् प्रत्याहारे आगच्छति वा? आगच्छति खलु? कथम् आगच्छति? अयून् इति उच्यते, आयून् इति थोड़ी न उच्यते। तो वहाँ एक मैंने सूत्र देखा, सवर्ण ग्रहण करने वाला, अनुदित सवर्णस्य चा प्रत्ययः, तेन सूत्रेण यः सवर्णी वर्तते तस्य ग्रहणं तु भवति एव। अण् इति कथनेन, अ इति कथनेन ह्रस्वाकारादेशे यद्यपि सूत्रे उच्यते तत्र ह्रस्वस्यापि ग्रहणं क्रियते, दीर्घस्यापि ग्रहणं क्रियते, प्लुत स्वरस्यापि ग्रहणं क्रियते। हल् इति कथनेन तथैव सर्वत्र अच् इति कथनेन सर्वेषां स्वराणां, लघूनां, दीर्घानां, गुरूणां, प्लुतानां सर्वेषां ग्रहणं भवति। अस्तु, आकारः तत्र इन्क्लूड् भवति एव इति कृत्वा अधुना शकारस्य स्थाने विकल्पेन छकारादेशः सच्छास्त्रम् इति रूपम् अभूत्। यत्र छकारादेशः न भवति तत्र तु सच्छास्त्रम् इति रूपं भवति। अपरम् उदाहरणम्, अधुना वाक् प्लस् शरः। वाक्शरः इत्यत्र किं किं भवति? अत्र किञ्चित् भेदः भवितुम् अर्हति। किं किं भवति एकवारं वदन्तु। अत्र श्चुत्वं तु न भवति। चेत् वाक् इति शब्दः आसीत्, तस्य खरीच प्रथमतया जी इस् ओन्ली चर्त्वं चर्त्वं तु भवति एव। सर्वप्रथमतया पदान्त कश्चन शब्दः वर्तते चेत् सर्वदा तत्र जष्ट्वं भवति। वाक् इति शब्दः पदान्तः वर्तते। वस्तुतः सः वाच् इति शब्दः चकारान्तशब्दः, मूलशब्द प्रातिपदिकम् अस्ति वाच्। तस्य श्चोः कुः इति सूत्रम् अग्रे अस्माभिः पठिष्यते। तेन च वर्गस्य क वर्गः भवति, तेन वाक् इति भवति। अस्तु, यदा वाक् क्रियते पदान्त अयं शब्दः वर्तते, तस्य ककारस्य जष्ट्वं भवति। बाय झलां जशोन्ते पदान्ते झलां जष्ट्वं स्यात्। पदान्तशब्दः आसीत् इति कृत्वा तत्र वाग् इति रूपं भवति। अधुना गकारः वर्तते, गकारात् परं कठोरवर्णः वर्तते, खर् प्रत्याहारस्थ शकारः वर्तते। खरि परे सति किं भवति? खरीच इति सूत्रेण चर्त्वं भवति, पुनः ककार एव भवति। अस्तु, अधुना स्तोश्चुनाश्चुः अत्र भवति वा इति प्रश्नः। गत उदाहरणे तु अस्माभिः श्चुत्वं कृतम्, अत्र भवति वा? अत्र सकारतवर्ग अस्ति वा इति अन्वेष्टव्यम्। सकारः अपि नास्ति, वर्गः अपि नास्ति इति कृत्वा तस्य प्रवृत्तिरेव नास्ति, तस्य सूत्रस्य श्चुत्वं न भवति, श्चुत्वं न भवति इति कृत्वा साक्षात् षष्ठोटी। तेन सूत्रेण किं जय प्रत्याहारे ककारः आगच्छति वा? निश्चयेन आगच्छति। तस्य परे शकारः अस्ति वा? अस्ति। तस्मात् अनन्तरम् अट् प्रत्याहारस्थ कश्चन वर्णः अस्ति वा? शकार उत्तर अकारः वर्तते, अस्ति। इति कृत्वा शकारस्य विकल्पेन छकारादेशः भवति। तेन वाक्क्षरः इति एकं रूपं,
यत्र अभावः वर्तते छत्वाभावे वाक्षरः इति रूपम्। अवगतं? यदि इदं सूत्रम् अवगतं चेत् तत्र एकं वार्तिकं पठ्यते तदपि अवगमिष्यते। अस्तु, पठन्तु। छत्वम् अम् इति वाच्यं वार्तिककाराः अधुना वदन्ति। ते वदन्ति भवद्भिः यत् सूत्रं निर्मितं षष्ठोटी इति, तत्र अटि अटि यद् उच्यते तद् न वक्तव्यं। तत्र किं वक्तव्यम्? अमि इति वक्तव्यं। छत्वसन्धिप्रकरणे यद् भवद्भिः अटि इति उच्यते षष्ठोटी, तथा न पठनीयं सूत्रं। कथं पठनीयं? षष्ठोमि इति वक्तव्यं। पश्यन्तु, तैः लिखितं वर्तते छत्वम् अम् नाम अमि पर्ये सति इति वाच्यम्। तस्य सूत्रार्थः कथं कर्तव्यः? सः एव सूत्रार्थः। यदा यदा कस्मिंश्चित् सूत्रे वार्तिकं पठ्यते तद् वार्तिकं तत्र मेलनीयं सूत्रेण सह। जब जब कभी भी वार्तिक पढ़ा जाएगा, जिस सूत्र में पढ़ा जाएगा ना, उस सूत्र के साथ जोड़ देना है। जैसे कि यहाँ क्या बोला गया? छत्वम् अमीति वाच्यम नाम किं? पूर्वं यः सूत्रम् आसीत् सः सूत्रार्थः कथम् आसीत्? झयः परस्य शस्य छः अटि इति उक्तम् आसीत्। अत्र किम् इन्क्लूड् करणीयम्? अमि इति करणीयं। तेन किं सूत्रं भविष्यति? षष्ठोमि इति भविष्यति। अधुना सः एव स्थितिः। किमर्थम् अमि इति वक्तव्यम्? उच्यते तस्य आवश्यकता भवति। तादृक् उदाहरणं शास्त्रेषु उपलभ्यते। उदाहरणं किं? तत् प्लस् श्लोकेन। तत् प्लस् श्लोकेन। श्लोकेन इति एकः शब्दः मया स्पष्टतायै भिन्नः भिन्नः कृतः। अस्तु, दकारः झय प्रत्याहारे आगच्छति वा? तत्र दकारस्य सार्वप्रथमेन तत्र तकारः भवति, तकारस्य जकारः भवति, जकारस्य चुत्वं कृत्वा खरीच इत्यनेन तच् इति भवति। अस्तु, तत्र चिन्तयन्तु, तच् इति वर्तते। चकारः झय प्रत्याहारे आगच्छति वा? आगच्छति। शकारः तस्मात् अनन्तरं वर्तते। शकारात् परे यदि अम् इति न उच्यते चेत् तत्र तत् श्लोकेन इति रूपं साधयितुं न पारयामः। किन्तु शास्त्रेषु तत् श्लोकेन इति रूपं तु उपलभ्यते। यदि तस्य साधुरूपत्वं साधनीयं चेत् किं कर्तव्यम्? अमि इति पठनीयम्। यदि अमि इति न पठ्यते, केवल अटि इति पठ्यते चेत् अत्र शकारस्य छकारादेशः एव न भवति। कस्मात्? लकारः अट् प्रत्याहारेण आगच्छति। हयवरट्, अत्र एव अट् प्रत्याहारः भवति खलु? लण् इति तु इन्क्लूड् न भवति। इति कृत्वा वार्तिककाराः वदन्ति तत्र अम् इति वक्तव्यम्। अम् कथनेन किं किम् आगच्छति? अधुना अम् प्रत्याहारे किं किं भवति? सर्वेपि स्वराः, हकारः पुनः अन्तस्थाः सर्वेपि, तथा प्रत्येकवर्गस्य पञ्चमाक्षरं, पञ्चमाक्षरं तत्र इन्क्लूड् भवति। तेन किं? लकारः आगतः अमि इति कथनेन। यदा षष्ठोमि इति उच्यते चेत् अस्य शकारस्य किं भविष्यति? छकारादेशः भविष्यति। अस्तु, तेन किं? तत् श्लोकेन इति रूपं साध्यते, तत् श्लोकेन इति रूपम् उपलभ्यते। इति कृत्वा वार्तिककारैः यत् अनुक्तम् आसीत्, वस्तुतः अत्र वक्तव्यम् अमि इति वक्तव्यं। यदि अमि इति न उच्यते, अमि इति न उच्यते चेत् तत् श्लोकेन इति रूपम् एव न कर्तुं शक्नुमः। इति कृत्वा तैः किञ्चित् ऐड् कृतं सूत्रे। अस्तु, यदा छकारादेशः भवति तत्र एतादृक् रूपं भवति। यत्र छकार अभावः वर्तते, छकार अभावः वर्तते, तत्र तत् श्लोकेन इति रूपं भवति। अस्तु, तदेव झयः पञ्चम्यन्तं, शकारः षष्ठ्यन्तं। षष्ठी इति पदं सूत्रे आगच्छति चेत्
सः स्थानी वर्तते इति ज्ञातव्यं, यत्र आदेश आगमाः भवन्ति, यत्र चेञ्ज् इस् गोयिङ्ग् टु हेपन्। स्थानी। अस्तु, शकारस्य स्थाने छत्वम्। उदाहरणं किं? तत् श्मश्रु इति अपरम् उदाहरणं। श्मश्रु इत्यत्र शकारः अस्ति, शकारात् परं मकारः वर्तते, मकार अट् प्रत्याहारेण आगतः इति कृत्वा षष्ठोटि इति सूत्रस्य प्रवृत्तिः तत्र नासीत्। किन्तु तत् श्मश्रुः इति रूपं तु उपलभ्यते। तत् रूपं कथं साधनीयं? वार्तिककाराः वदन्ति अमीति वाच्यम्, अमि इति वक्तव्यं सूत्रे, न तु अटि। तेन किं भविष्यति? अमि इति कथनेन मकारस्य अपि ग्रहणं तत्र भवति। मकारे परे सति, शकारात् परे यदि मकारः वर्तते चेत् तस्य शकारस्य छकारः भवति, तेन रूपद्वयम्। अस्तु, तथैव वाक् प्लस् शरः, इदं तु मया पूर्वमेव उदाहरणं कण्टिन्यू कृतं, तद् भिन्नम् अत्र स्यात् किञ्चित्। अस्तु, एकं पर्याप्तं वर्तते। अग्रे सरामः। अस्ति वा समयः? 5 निमेषाः सन्ति। अग्रे गच्छामः। अग्रिमं सूत्रम् अतीव सरलं वर्तते। मोनुस्वारः इति सूत्रं पठामः। मोनुस्वारः इति सूत्रं, तस्य अर्थः मान्तस्य पदस्य अनुस्वारः भवति कदा? हलि परे सति। अधुना पश्यन्तु, षष्ठ्यन्तं पदं किं? मान्तस्य पदस्य, नाम किं? तत्र चेञ्ज् इस् गोयिङ्ग् टु हेपन्। ओके, ठीक है। ततः अनुस्वारः आदेशः भवति, प्रथमान्तं पदम् अनुस्वारः। निमित्तं किं? हलि परे सति। हलि परे सति मकारान्तस्य पदस्य अनुस्वारः भवति इति अर्थः। तस्य कृते क्रमः एवं वर्तते। हलि इत्यस्य अनुवृत्तिः कुतः आगता? तस्य कृते इदं ज्ञातव्यं। हलि सर्वेषाम् इति तृतीयाध्याये इदं सूत्रं वर्तते। ततः अनन्तरम् इदं सूत्रम् आगच्छति मोनुस्वारः। हलि इति पदस्य अनुवृत्तिः एतस्मात् सूत्रात् भवति, हलि सर्वेषाम् इत्यस्मात् सूत्रात्। अन्यत्तु सूत्रे एव वर्तते। मः इत्यस्य अर्थः म अन्तस्य पदस्य, मः इति कथनेन मान्तस्य पदस्य इति अर्थः भवति। अनुस्वारः इति तु सरलः एव, अनुस्वारः भवति, अनुस्वारः स्यात्, किन्तु हलि इति पदम् अस्मिन् सूत्रे नासीत् इति कृत्वा तस्य अनुवृत्तिः गतसूत्रात् भवति। अस्तु, तेन किं? हरिं वन्दे इति रूपं। मः इति षष्ठ्यन्तं, तस्य अर्थः एवं कृतः मान्तस्य पदस्य। अनुस्वारः इति प्रथमाविभक्ति एकवचनं वर्तते। हलि इति सप्तम्यन्तं भवन्तः अवगच्छन्ति अधुना। पदम् इत्यस्य कः अर्थः? सुप्तिङन्तं पदम् इति सूत्रं। सुबन्तं तिङन्तं पदसंज्ञं स्यात्। यस्य अन्ते सुप्रत्ययाः भवन्ति, यस्य अन्ते तिङन्तप्रत्ययाः वा भवन्ति, तस्य पदसंज्ञा भवति। पदसंज्ञा अपि अस्माभिः पठिता। अस्तु, अधुना पश्यन्तु। पदान्ते यदि मकारः अस्ति, पदान्ते यदि मकारः अस्ति, ततः अनन्तरं यदि हल् प्रत्याहारस्थ कश्चन वर्णः भवति चेत् तत्र अस्य मकारस्य स्थाने अनुस्वारः भवति इति अर्थः। अनुस्वारः नाम सः बिन्दुः, तत्तु मया लेखितुं अहं न शक्नोमि इति कृत्वा साक्षात् अनुस्वारः इति एव पदं तत्र लिखितम्। अस्तु, उदाहरणं किं? हरिं वन्दे इति पदं। हरिम् इति स्वतन्त्रं पदं, द्वितीया विभक्त्यन्तं पदं वर्तते। द्वितीया विभक्ति एकवचनं वर्तते। हरिम्, अहं हरिं वन्दे। तत्र पदान्तशब्दः वर्तते हरिम्। पदस्य अन्ते मकारः अस्ति वा? अस्ति। मकारात् परं हल् प्रत्याहारस्थ कश्चन वर्णः अस्ति वा इति अन्वेष्टव्यं। वकारः हलि आगच्छति वा?
आगच्छति। हल् प्रत्याहारे हयवरट् लन् हयव वकारः अस्ति इति कृत्वा तस्य मकारस्य किं भवति? अनुस्वारः भवति। अनुस्वार चेत् हरिं वन्दे इति सरलं रूपं। गृहं गच्छति तथैव मकारः आसीत्, तस्य किं करणीयम्? अनुस्वारः कर्तव्यः। केन? मोनुस्वारः इति सूत्रेण। अस्तु, गृहम् आगच्छति, अथवा यदि पदान्ते गृहं यदि लिखामः चेत् साधु वा इति कश्चन पृच्छेत्। गृहम् आगच्छति इति रूपं साधु वा? न। अत्र अनुस्वारः आदेशरूपेण भविष्यति वा? न भविष्यति। कस्मात् न भवति? सूत्रार्थः एवमस्ति, म अन्तस्य पदस्य अनुस्वारः भवति, किन्तु निमित्तं किं स्यात्? हलि परे सति हल् भवेदेव। यदि अग्रे हल् प्रत्याहारस्थवर्णः न भवति चेत् अस्य अनुस्वारः अपि न भवति। अस्तु, अत्र अनुस्वारः एव न भविष्यति। यदि एवं लिखन्ति चेत् असाधुरूपम् अशुद्धं रूपम् इति। अस्तु, पदान्तः कश्चन शब्दः वर्तते यथा गृहं, तस्य अन्ते अनुस्वारः स्थापितुं शक्नुमः वा इति चेत् न। कस्मात्? हलि इति उक्तत्वात्, हल् इति वचनात्। चेत् यदि स्वराः अग्रे भवन्ति चेदपि न साधुरूपं। यदि गृहम् इति शब्दः अन्ते वर्तते पदान्ते तदापि अनुस्वारः न कर्तव्यः। अस्तु, एतावता अद्य अलं। यदि प्रश्नाः सन्ति चेत् अन्यत् मीटिङ्ग् वयं जायिन् कुर्मः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ।